श्रीरङ्गनाथेन्द्रकमलाकाशगोचरवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत नः शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ॐ स्वस्ति श्रीमदखिलाण्डकोटिब्रह्माण्डनायकानां निखिलजगदाधार सृष्टिस्थितिसंभौम्य पुट्टपर्ते क्षेत्रे कृतावताराणाम् ईश्वरां वासुदानाम् उरगशयनानां पन्नगविभूषितानां काषायाम्बरकपोलपलकजटामकुटमण्डितानाम् अभयहस्तप्रदानां साधुमानसशोभितानां सर्वमत ऐक्यस्वरूपाणां प्रेमाभिवर्षकाणां प्रियवचनानां सकलप्राणिषु स्नेहप्रेमप्रबोधकानां मानवसेवा एव माधवसेवा इति प्रबोधकानाम् अर्थिनाम् अपेक्षितार्थदायिनाम् सकलजीवस्य जीवनाधारभूत विद्या वैद्य अन्न जलादिजीविका प्रदातॄणां प्रेमभरित सेवा संवलित मार्गप्रदर्शकानां तद्वारा सर्वभूतेषु आत्मभावप्रबोधकानां सत्य धर्म शान्ति प्रेम अहिंसाख्य सन्मार्ग प्रतिष्ठापकानां पुट्टपर्ते भुवन चक्रवर्ती श्री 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 सत्यसायीश्वराणां चरणकमलयोः सप्रेमपूर्वकं नमस्कारान् समर्पयामः। ओम श्री साई राम। Seeking Bhagavan's permission and blessings, we will be starting the Ekadasha Rudra Parayanam. After the initial Shuklam Varadaram and Pranayamam, we will be doing the Mahasankalpam, and in one place, whatever individual prayers you have, you can offer it at Bhagavan's lotus feet, and Swami will definitely bless you and fulfill all those desires. So now we will be starting the puja kramam. Om Shuklam Paradaram Vishnum Shashivarnam Chadurbhujam Prasannavadanam Dhyayet Sarva Vignobashantage. Om Bhuh Om Bhuvaha Ogum Suvaha Om Mahaha Om Janaha Om Tabaha Ogum Satyam
ಓಂ ತತ್ಸವಿತುರ್ವರೇಣ್ಯಂ ಭರ್ಗೋ ದೇವಸ್ಯ ಧೀಮಹಿ ಧಿಯೋ ಯೋ ನ ಪ್ರಚೋದಯಾತ್. ಓಂ ಆಪೋ ಜ್ಯೋತಿರಸೋಮೃತಂ ಬ್ರಹ್ಮ ಭೂರ್ಭುವಃ ಸುವರೋ. ಮಮೋಪಾತ್ತ ಸಮಸ್ತ ದುರಿತ ಕ್ಷಯದ್ವಾರ ಶ್ರೀ ಸತ್ಯಸಾಯೀಶ್ವರ ಪ್ರೀತ್ಯರ್ಥಂ ಶುಭೆ ಶೋಭನೆ ಮುಹೂರ್ತೆ ಆದ್ಯ ಬ್ರಹ್ಮಣಃ ದ್ವಿತೀಯ ಪರಾರ್ಥೆ ಶ್ವೇತವರಾಹ ಕಲ್ಪೆ ವೈವಸ್ವತ ಮನ್ವಂತರೆ ಅಷ್ಟಾವಿಂಶತಿತಮೇ ಕಲಿಯುಗೆ ಪ್ರಥಮೇ ಪಾದೇ ಜಂಬೂದ್ವೀಪೆ ಭಾರತವರ್ಷೇ ಭರತಖಂಡೇ ಮೇರೋಃ ದಕ್ಷಿಣೇ ಪಾರ್ಶ್ವೇ ಮಹಾರಾಷ್ಟ್ರದೇಶಸ್ಯ ಡಾಗಿನಿ ಕ್ಷೇತ್ರೇ ದ್ವಾದಶ ಜ್ಯೋತಿರ್ಲಿಂಗೇಶು ವಿಖ್ಯಾತಃ ಭೀಮಾಶಂಕರ ದೇವಾಲಯಸ್ಯ ಪ್ರಾಂಗಣೇ ವಿಶ್ವಾವಸು ನಾಮ ಸಂವತ್ಸರೇ ಉತ್ತರಾಯಣೇ ವಸಂತ ಋತೌ ಜ್ಯೇಷ್ಠಮಾಸೇ ಶುಕ್ಲಪಕ್ಷೇ ಅದ್ಯ ಷಷ್ಟ್ಯಾಂ ಶುಭತಿಥೌ ವಾಸರಃ ವಾಸರಸ್ತು ಭಾನುವಾಸರಯುಕ್ತಾಯಾಂ ಶುಭಯೋಗ ಶುಭಕರಣ ಏವಂ ಗುಣ ವಿಶೇಷೇಣ ವಿಶಿಷ್ಟಾಯಾಂ ಆಶ್ಲೇಷಾ ನಕ್ಷತ್ರಯುಕ್ತಾಯಾಂ ಶ್ರೀ ಸತ್ಯಸಾಯೀಶ್ವರಸ್ಯ ಜನ್ಮಶತಾಬ್ದೀಂ ಉದ್ದಿಶ್ಯ ಸಂಕಲ್ಪಿತ ದ್ವಾದಶ ಜ್ಯೋತಿರ್ಲಿಂಗೇಶು ಪ್ರಚಲಿತಮಾನಾಃ ಏಕಾದಶ ರುದ್ರಜಪ ಪಾರಾಯಣ ಸನ್ನಿವೇಶೇ ಅದ್ಯ ಸಾಯಿ ಭೀಮಾಶಂಕರ ಸ್ವಾಮಿನಃ ಚರಣಸನ್ನಿಧೌ ಅಸ್ಮಿನ್ ಭೂಮಂಡಲೇ ಸ್ಥಿತಾನಾಂ ಸಮಸ್ತ ಜೀವರಾಶೀಣಾಂ ಕ್ಷೇಮ ಸ್ಥೈರ್ಯ ವಿಜಯ ಆಯುರಾರೋಗ್ಯ ದೃಢಗಾತ್ರತಾಂ ಚ ಸಿದ್ಧ್ಯರ್ಥಂ. All of you, please tell Maya Sankalpita. Here, whatever personal prayers you have, think of your kith and kin or someone who needs Bhagavan's blessings, someone who is suffering, or children's education, or any other things, whatever personal prayers you have, you can offer it at Bhagavan's lotus feet now. कार्यसिद्ध्यर्थं नवग्रहदोष परिहारार्थं श्री सत्यसायीश्वर स्वामिनः चरणकमलयोः अचञ्चल दृढ निष्कपट भक्ति
भक्तिं च सिद्ध्यर्थं श्री सत्यसाई सेवा समस्तायां सेवा सौभाग्य सिद्ध्यर्थं श्री सत्यसाई समस्तायां भक्तानां मध्ये अन्योन्य ऐकमत्यप्राप्त्यर्थं लोकक्षेमार्थं एकादशवारं रुद्रजपं वयं करिष्यामः मानं शिवात्मानं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रकं गङ्गाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशाङ्काङ्कं नागयज्ञोपवीतिनं व्याघ्रजं रोत्तरीयं च वरेण्यमभयप्रदं कमण्डलक्षसूत्राणां धारिणं शूलधारिणं ज्वलन्तं पिङ्गलजटं शिखामुद्योतधारिणं बृहस्कन्दसमारूढम् उमादेहार्धधारिणम् अमृतेनाप्लुतं शान्तं दिव्यभोगसमन्वितं दिग्देवतसमायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवम् अक्षरमव्ययम् सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम् एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत् प्रजनने ब्रह्मा तिष्ठतु पादयोः विष्णुस्तिष्ठतु हस्तयोः हरस्तिष्ठतु बाह्वोः तिष्ठतु जठरे अग्निस्तिष्ठतु हृदये शिवस्तिष्ठतु कंठे वसवस्तिष्ठन्तु वक्त्रे सरस्वती तिष्ठतु नासिकयोः वायुस्तिष्ठतु नयनयोः चन्द्रादित्यो तिष्ठेताम् कर्णयोरश्विनौ तिष्ठेताम् ललाटे रुद्रस्तिष्ठन्तु मूर्ध्यादित्यास्तिष्ठन्तु शिरसि वमादेवस्तिष्ठतु शिखायां वामदेवस्तिष्ठतु पृष्ठे पिनाकी तिष्ठतु पुरतः शूली तिष्ठतु पार्श्वयोः शिवाशङ्करो तिष्ठेताम् सर्वतो वायुस्तिष्ठतु ततो बहिः सर्वतोऽग्निज्वालामाला परिवृतस्तिष्ठतु सर्वा देवता यथास्थानं तिष्ठन्तु मां रक्षन्तु सर्वान् भक्तजनान् रक्षन्तु ॐ अग्निर्मे वाजिश्रितः वाग्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रिता शरीरगं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसुश्रिताः लोमानि हृदये हृदयं मयि
अहममृते अमृतं ब्रह्मणि इन्द्रो मे बले स्थितः बलगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यौ श्रितः मन्युर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आत्मा आत्मनि श्रितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनरागूतमागात् वैश्वानरो रश्मिभिर्मावृतानः अन्तस्तिष्ठत्वमृतस्य गोपाः ॐ शान्ति शान्ति शान्तिः ॐ अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोरऋषिः अनुष्टुप् छन्दः सङ्घर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एषो रुद्रो देवता नमः शिवायेति बीजम् शिवतरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्ब सदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः ॐ दशपूर्णमासात्मने तर्जनीभ्यां नमः ॐ चातुर्मास्यात्मने मध्यमाभ्यां नमः ॐ निरूढपशुबन्धात्मने अनामिकाभ्यां नमः ॐ उदिष्टोमात्मने कनिष्ठिकाभ्यां नमः ॐ सर्वकृत्वात्मने करदलकरपृष्ठाभ्यां नमः ॐ अग्निहोत्रात्मने हृदयाय नमः ॐ दशपूर्णमासात्मने शिरसे स्वाहा ॐ चातुर्मास्यात्मने शिखायै वौषट् ॐ निरूढपशुबन्धात्मने कवचायम् ॐ ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट् ॐ सर्वक्रत्वात्मने अस्त्राय भट् भूर्भुवस्सुवरोम् इति दिग्बन्धः ध्यानम् आपातातलमस्तलान्दभुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्पाटितलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः आस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाकां जपन् ध्यायेत् ईप्सितसिद्धये ध्रुवपदं विप्रोऽभिषिञ्जे शिवम् ब्रह्माण्डद्व्याप्तदेहा वसतु हिमचुजा भासमाना भुजङ्गैः कण्ठे कालाकपर्दा कलितशशिकला चण्डकोदण्डहस्ता तृक्षा रुद्राक्षमाला प्रकटति विभवा वा मूर्तिभेदा रुद्रा श्रीरुद्रसूक्त प्रकटित विभव न प्रयच्छन्तु सौख्यम् ॐ शञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे शीलं च मे लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवादुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सूषा च मे सुदिनं च मे ॐ शान्ति शान्ति शान्तिः So I'm going to start the first avarti of Rudra Parayanam. Here mainly we will be praying to guide modern day children. We will be doing the prayers to mend the minds of modern day children, guiding them to follow the words of their parents, teachers and gurus. Sairam.
ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः नमो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय कृषिमते पतीन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः सूताय अन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्त्रदाय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पन्थीनां पतये नमो नमः कृष्णवीराय धावते सत्त्वनां पतये नमः नमः सत्नो सजोषसेवावर्धन्तु वाङ्गिरः युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रथितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे ध्यानश्च मे सुश्च मे चित्तञ्च महाधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च महोजश्च मे सहश्च आयुश्च मे जरा च आत्मा च मे तनूश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ॐ शान्ति शान्ति शान्तिः अनेन प्रथमवार रुद्रपारायणेन भगवान् सर्वात्मकः सर्वदेवता अतीतस्वरूप महादेवस्वरूपी सा ईश्वरः सुप्रीतो सुप्रसन्नो वरदो भूत्वा आधुनिकानां बालकानां सर्वेषु विषयेषु स्वीय मातापितृप्रदर्शित मार्गग्रहणसिद्ध्यर्थं शिक्षकाणां गुरूणां वचनानुसारित्वसिद्ध्यर्थं गृहस्थानां ज्येष्ठानां हितपरवचनेषु दत्तमतित्वसिद्ध्यर्थं च प्रार्थयतः वयं प्रार्थयामः। Sai Ram. In the second Avritti of Rudraparayanam, we will be praying for our youth's well-being and their spiritual progress. We will be praying to make the present-day youth to stay away from the adolescence-based problems, physically and biologically. Prayer to mend the mind of modern-day youth to respect parents, elders, and adhere to their words of guidance, engaging in bhakti and spiritual activities. Sai Ram. ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोतगिषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यात यशु शिवतमा शिवं बभूवते धनुः शिवा शरव्या यातवतया नो रुद्रमृडय याते रुद्र शिवा तनुरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषुङ्गिरिशन्त हस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसेः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगद यक्ष्मगुं सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहिगुश्च सर्वा आजम्भयन् सर्वा आश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षु श्रिता सहस्रशो वैशागुं हेडईमहे असौ यो वसर्पति लीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रभुञ्ज धन्वनस्त्वमुभयोराग्नियोर्ज्यां याश्च ते
हस्त इषवः पराता भगवो वप अवदत्यधनुस्त्वगम् सहस्राक्षशतेषु ते निशीर्य शल्यानां मुखा शिवो नः सुमना भव विज्यन्तनुः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याधे हेतिर्मीडुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधाय नातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो यैषुदस्तवारे अस्मन्निधेहितम् नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पतीनां पतये नमो नमो बब्लुषाय विव्याधिने नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विने क्षेत्राणां पतये नमो नमः सूताय हन्त्या यवनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः स्विकाविभ्यो जिघाघुं सद्भ्यो मुष्णतां पतये नमो नमो शिवद्भ्यो रक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः तन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो श्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्व्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुध्नियाय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च
वैयाय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरदाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो कृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु दिमते च नमस्तीक्ष्णेषवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईर्ध्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाद्याय च नमः षष्प्याय च भेन्याय च नमः श्रीकत्याय च प्रवाह्याय च नम इरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्ण्याय च नमः पन्याय च पर्णशद्याय च नमो पगुरमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमो वह्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वर्केभ्यो नमः आनर्हतेभ्यो नमः आमीवर्केभ्यः द्रापे अन्धसस्पते दरिद्र नीललोहिता येषां पुरुषाणाम् येषां पशूनां माभेर्मा रोमो येषां किञ्चनाममत् या ते रुद्र शिवा तनु शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृड जीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नः शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृदिक्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुरायजे पिता तदश्याम तव रुद्र प्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम् मानो वदे पितरं मोथ मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान् मानो रुद्रभामितो वधीर्भविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मे ते अस्तु रक्षा च नो अधि च देव ब्रूह्यदा च नः शर्म यच्चद्विबर्हाः स्तुहि श्रुतं गर्त सदंयुमानं मृगन्न भीममुपहत्नुमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा भगवद्भ्यस्तनुष्वमीढ्वस्तोकाय तनयाय मृडया मीढुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरित विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवा शितिकण्ठा शर्वा अधः क्षमाचराः
नीलग्रीवाश्रितिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पदां पतिरक्षय ऐलभृदाय व्युदः ये तीर्थानि प्रचरन्ति सखावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने मदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्या ये एन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतीचीर्दशोदीचीर् दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यन्द्विष्मो यश्च नो द्वेष्टितं भोजम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् जैष्यं च आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्बश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथं च मरुद्धं च मरुद्धिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे ॐ शान्ति शान्ति शान्तिः अनेन द्वितीयवाररुद्रजपेन भगवान् सर्वात्मकः शिवस्वरूपी श्रीसत्यसायीश्वरः सुप्रीतो सुप्रसन्नो वरदो भूत्वा यौवनप्रयुक्तात् सकलात् मानसिकात् शरीराच्च बाधात् निखिला युवकाः युवत्यः च निवृत्ताः भवन्तु इति प्रार्थयत वयं प्रार्थयामः. We will move to the third round of Ekadasha Rudram. This will be a prayer for senior citizens' health and well-being. We pray for the speedy recovery of all seniors suffering from common disorders and diseases like diabetes, high blood pressure and heart problems, ensuring overall healthy living. Sai Ram. Om Namo Bhagavate Rudraya. Om Namah Shivaya. Sundam Pushtivardhanam Urvarukamiva Bandhanam Mrityormuksheeyamamritaat. Shancha me mayascha me priyancha me no kamascha me somanasascha me bhadrancha me shreyascha me vasyascha me yashascha me bhagascha me dravinancha me yantacha me dhartacha me kshemascha me dhrutischa me vishwancha me mahascha me sauvitcha me jnatrancha me suscha me prasoscha me srirancha me layascha marutancha me mrutancha me yakshmancha me namayaccha me jeevatuscha me dirghayutvancha me namitrancha me भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुधिरञ्च मे ॐ शान्ति शान्ति शान्तिः. अनेन तृतीयवार रुद्रपारायणेन भगवान् सर्वात्मकः सर्वदेवता अतीतस्वरूप रुद्रस्वरूपे साईश्वरः सुप्रीतो सुप्रसन्नो वरदो भूत्वा सर्वेषां मधुमेह रक्तचाप हृदयरोगादि आनुवंशिक व्याधिभिः अपीडितत्वसिद्ध्यर्थं पीडितानां च सर्वेषां तेभ्यः व्याधिभ्यः नियतनिवारणार्थं च प्रार्थयत वयं प्रार्थयामः. Sai Ram. Now we will be doing the fourth Avritti of Rudraparayanam.
wherein which we will be praying for dharmic living. It will be a prayer to guide all people as taught by our beloved Bhagavan Sri Satya Sai Baba, Papa Bhiti, Deva Priti and Sankhanidhi, and to avoid all sinful actions, embrace divine love and practice right conduct and righteousness in all matters. Sairam. Om Namo Bhagavate Rudraya. Om Namaste Rudramanyavauto Taishave Namaha. Namaste Astu Dhanvane Bahubhyam Utate Namaha. Ya Taishu Shivatama Shivam Babhuvate Dhanuhu. Shiva Sharavyaya Tavatayano Rudramridaya. Ya Te Rudra Shiva Tanura Ghora Papakashini. Tayanastanu Ashantamaya Girishanta Bichakashihi. Yamishungirishanta Haste Bibhashyastave. Shivangiritratangurumahi Gumsif Purushan Jagata. Shive Navachasa Tvagirishacha Vadamasi. Yathana Sarvamijjagada Yakshmagum Sumana Asada. Adhyavochadari Vakta Prathamo Daivyo Bhishaka. Ahigashcha Sarva Anjambayan Sarva Ashrayato Dhanyaha. असौयस्ताम्रो अरुण उत बभ्रुस्सु मङ्गलः ये चेमागुं रुद्रा अभितो दिक्षु श्रिता सहस्रशो वैशागुं हेड ईमहे असौयो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृळयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्थियोर्ज्याम् याश्च ते हस्तैषवः पराता भगवो वप अवतत्य धनुस्त्वगुं सहस्राक्षशतेषु ते निशीर्य शल्यानामुखा शिवो नः सुमना भव विज्जन्धनुक्कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मीढुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधाय नातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुदिस्तवारे अस्मन्निधेहितम् नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बभ्लुषाय विव्याधिनेनानां पतये नमो नमो हरिकेशायोपभीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमो निहुभाय शङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रिकाविभ्यो जिघागुं सद्भ्यो मुष्णतां पतये नमो नमोऽसि मद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो
नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्तृकुंहरेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुध्न्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धिमते च नमस्तीक्ष्णे च वे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूध्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः वार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाद्याय च नमः षष्ठ्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः इरिण्याय च प्रपथ्याय च नमः किंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पगुरमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमो वाक्किरिकेभ्यो देवानागुमृतयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः निर्हतेभ्यो नमः आमिवत्केभ्यः द्रापे अन्धसस्पदे दरिद्रन्नीललोहिता येषां पुरुषाणाम् येषां पशूनां माभेर्मा रोमो येषां किञ्चनामवत्
या ते रुद्र शिवा तनु शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजीतया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रब्रवामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्छञ्च योश्चमनुराय चे पिता तदश्याम तव रुद्र प्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधीः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रोह्यता च न शर्म यच्छद्विबर्हाः स्तुहि श्रुतं गर्त सदैयुवानं मृगन्न भीममुपात्नुमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुष्वमीढ्वस्तोकायतनयाय मृडय मीढुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्युवसान आचर पिनाकं बिभ्रदागहि विकिरित विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा शर्वा अधः क्षमाचराः नीलग्रीवाश्चितिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां प्रतिरक्षय ऐलभृदाय व्युधः ये तीर्थानि प्रचरन्ति श्रुगावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्या ये एन्तरिक्षे ये दिव्येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यद्विष्मो यश्च नो द्वेष्टितं भोजम्भे दधामि त्र्यम्बकैर्जामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च म औद्भिद्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मे नञ्च मे क्षुश्च मे व्रीहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे ॐ शान्ति शान्ति शान्तिः अनेन तुरीयवाररुद्रजपेन भगवान् सर्वात्मकः शङ्करस्वरूपी श्री सत्यसायीश्वरः सुप्रीतो सुप्रसन्नो वरदो भूत्वा श्री सत्यसाई बाबा उपदिष्टरीत्या सर्वेपि जनाः पापकर्मसु अधार्मिकेषु विषयेषु भीतिं दैविकेषु विषयेषु प्रीतिं संगविषयेषु नीतिं च पालयेयुः इति प्रार्थयत वयं प्रार्थयामः।
we are moving ahead to the 5th Avritti of the Ekadasha Rudram. This will be for the prayers for the universal way of right living. We pray to make each individual understand, abide by, and follow that there is only one caste, the caste of humanity. There is only one religion, the religion of love. There is only one language, the language of the heart. There is only one law, the law of karma. There is only one God, He is omnipresent, and achieve beauty in their character and living. Sai Ram. Om Namo Bhagavate Rudraya Suvandivartanam Uruparvamiva Vandana अस्माच मे मृत्तिकाच मे गिरयश्च मे पर्वताश्च मे शिखताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे सीसञ्च मे त्रपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च म आपश्च मे वीरुधश्च म ओषधयश्च मे कृष्टवच्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ताम् वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे एमश्च मे इतिश्च मे गतिश्च मे ओम शांति शांति शांतिः अनेन पंचमवार रुद्रपारायणेन भगवान् सर्वात्मकः सर्वदेवता अतीतस्वरूप नीललोहितस्वरूपी साईश्वरः सुप्रीतो सुप्रसन्नो वरदो भूत्वा अमुष्मिन् लोके विद्यमानाः सर्वे अपि मानवाः श्री सत्यसाई बाबा स्वामिनाम् एका एव लोके विद्यमाना जातिः सा मानवता एकः एव लोके विराजमानः धर्मः स प्रेम एका एव भाषा सा हृदयाङ्गमा मानसिकी भाषा लोके एकः एव नियमः स सम्यगवगत्य तदनुगुणं जीवनं परिपाल्य आत्मीय वेश्याय च नमः पागुं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्याय च पर्णशद्याय च नमो पगुरमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वकेभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहित एषां पुरुषाणाम् एषां पशूनां मा भेमा रोमो एषां किञ्चन ममत या ते रुद्र शिवा तनु शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृड जीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्छञ्चयो च मनुराय जे पिता तदश्याम तव रुद्र प्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधीः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान् मानो रुद्रभामितो बधिर्हविष्मन्तो नमसा विधेमते आरात्ते गोब्न उत पूरुषग्ने क्षयद्वीराय सुम्नमस्मे ते अस्तु रक्षा च नो अधि च देव ब्रूयधा च न शर्म यच्छद्विबर्हाः स्तुहि श्रुतं गर्त सदयुवानं मृगन्न भीममुपहत्नुमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुष्वमीढ्वस्तोकाय तनयाय मृडय
मीडुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि विकिरित विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रयोजनेव धन्वानि तन्मसि अस्मिन् महत्यर्णवे एन्तरिक्षे भवा अधि नीलग्रीवाशितिकण्ठाः शर्वा अधः क्षमाचराः नीलग्रीवाशितिकण्ठा दिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथिरक्षय ऐलभृदायव्युधः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजनेव धन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्या ये एन्तरिक्षे ये दिव्येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यन्विष्मो यश्च नोद्वेष्टितं वोजम्भे दधामि यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे दाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे श्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे ॐ शान्ति शान्ति शान्तिः अनेन षष्ठवार रुद्रजपेन भगवान् सर्वात्मकः ईशानस्वरूपी श्री सत्यसायीश्वरः सुप्रीतो सुप्रसन्नो वरदो भूत्वा भगवतः उपदेशानुसारं प्राप्तस्य अर्थस्य धर्मौपैकत्वसिद्ध्यर्थं कामस्य च मोक्षप्राप्तौ सहकारित्वसिद्ध्यर्थम् इत्थं सर्वेषामपि जनानां चतुर्विध पुरुषार्थफलसिद्ध्यर्थं प्रार्थयत वयं प्रार्थयामः. Next आवृत्ति, which is the 7th आवृत्ति of Ekadasha Rudram. This is for prayer for food security in the world. We pray for the continuous flourishing of agriculture and food-related industries, ensuring food security for future generations and eliminating the threat of famine and drought all over the world. Sai Ram. Om Namo भगवते स्थानश्च मे शुक्रश्च मे बन्धे च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुदुग्रहाश्च मे दिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे आर्योजनश्च मे ॐ शान्ति शान्ति शान्तिः. अनेन सप्तमवार रुद्रपारायणेन भगवान् सर्वात्मकः सर्वदेवता अतीतस्वरूप विजयस्वरूपी साईश्वरः सुप्रीतो सुप्रसन्नो वरदो भूत्वा कृषिकर्मणि
खाद्य निर्माण संबंध कार्येषु च निरंतर विकास सिद्ध्यर्थम पर्याप्त पुरोगति सिद्ध्यर्थम तद्वारा अधुना विद्यमानानाम् अग्रे जनिष्यमानानां च सर्वेषां द्विपदां चतुष्पदां च आहारादि व्यवस्थासु दौर्भिक्षं न स्यात् इति प्रार्थयत वयं प्रार्थयामः. Now we will be doing the 8th round of the Rudra Parayana for prevention of disasters and ecological imbalance. We will be praying for the protection of all living beings in the planet from human-made ecological disasters, air pollution, deadly diseases like COVID, and polluted water resources that threaten their lives. Saira. ओम नमो भगवते रुद्राय. ओम नमस्ते रुद्रमन्यव उदोत इषवे नमः. नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः. यात इषु शिवतमा शिवं बभूव ते धनुः. शिवा शरव्याय तव तया नो रुद्रमृणय. याते रुद्र शिवा तनूर घोरा पापकाशिनी. तया नस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः. यामिषुङ्गिरिशन्तहस्ते विभष्यस्तवे. शिवाङ्गिरित्रताङ्गु माहि गुंसे पुरुषं जगत्. शिवेन वचसा त्वा गिरिशा चावदामसि. यथा न सर्वमिज्जगद यक्ष्मगुं सुमना असत. अध्यवोचदति वक्ता प्रथमो दैव्योऽभिषक. अहेगश्च सर्वा आजम्भयन् सर्वा आश्रयातु धान्यः. असौ यस्ताम्रो अरुण उत बभ्रुः मङ्गलः. ये चेमागुं रुद्रा अभितो दिक्षु श्रुता सहस्रशो वैशागुं हेडईमहे. असौ यो वसर्पति नीलग्रीवो विलोहितः. उदैनं गोपा अदृशन्नदृशन्नुदहार्यः. उदैनौ विश्वा भूतानि सदृष्टो मृडयातिनः. नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे. अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः. प्रमुञ्च धन्वनस्त्वमुभयोराग्नियोज्याम्. याश्चते हस्त इषवः पराता भगवो वप. अवतत्य धनुस्वगं सहस्राक्षशते शुधे. निशीर्य शल्याना मुखा शिवो न सुमना भव. विज्रन् धनुः कपदिनो विशल्यो बाणवागुम् उत. अनेशन्नस्येषव आभुरस्य निषङ्गतिः. याते हेतिर्मे दुष्टमहस्ते बभूव ते धनुः. तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज. नमस्ते अस्वायुधाय नातताय धृष्णवे. उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने. परिते धन्वनो हेतिरस्मान् ऋणक्तु विश्वतः. अथो य इषुदिस्तवारे अस्मन्निदेहितम्. नमो हिरण्यबाहवे सेनान्ये दिशां च पतये. नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये. नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये. नमो नमो बभ्लुषाय विव्याधिनेन्नानां पतये. नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये. नमो नमो भवस्य हेत्यै जगतां पतये. नमो नमो रुद्राय तताविने क्षेत्राणां पतये. नमो नमः सूताय हन्त्याय वनानां पतये. नमो नमो रोहिताय सपतये वृक्षाणां पतये. नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये. नमो नमो भुवन्तये वायुवस्कृताय औषधीनां पतये. नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये. नमो नमः कृष्णवीताय धावते सत्त्वनां पतये. नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये. नमो नमः ककुभाय निषङ्गिने सेनानां पतये. नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये. नमो नमो वञ्चते परिवञ्चते सायूनां पतये. नमो नमो निचेरवे परिचरायारण्यानां पतये. नमो
नमः स्विकाव्यभ्यो जिघागुं सद्भ्यो मुष्णतां पदये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पदये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पदये नमो नमः इषुवद्भ्यो धन्वाभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो श्वपतिभ्यश्च वो नमः नमः आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रगंहतेभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः रक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयभ्यश्वनेभ्यश्च वो नमो नमः श्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेधुष्टमाय चेषुमते च नमो ओधस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्रयाय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुध्नियाय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषे चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो भूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च बध्याय च नमः अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्परीरङ्गुलयोदिशश्च मे यज्ञेन कल्पन्तामृक्च मे सावच मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतञ्च मे होरात्रयो दृष्ट्या बृहद्रतन्तरे च मे यज्ञेन कल्पेताम् ॐ शान्ति शान्ति शान्तिः। अनेन नवमवार रुद्रपारायणेन भगवान् सर्वात्मकः सर्वदेवता अतीतस्वरूप देवदेवस्वरूपी सा ईश्वरः सुप्रीतो सुप्रसन्नो वरदो भूत्वा मनोविकार नाशनाय सत्संस्कार वृद्धिकाय चरित्र शुद्धीकरणाय च परिपूर्तेः आत्मा संवेदनशीलता बोधयित्वा शुद्धतायां प्रपद्यते इति प्रार्थयता वयं प्रार्थयामः। Now, with Swami's blessings, we will be doing the
10th Avritti of the Rudra Parayanam for the world peace and harmony. We will be praying for establishing everlasting peace all over the world, love and compassion in every country, seeking global harmony and the well-being of all humanity. Sai Ram. Om Namo Bhagavate Rudraya. Om Namaste Rudramanyalo Daishave Namaha. Namaste Astu Dhanvane Bahubhyamutate Namaha. Ya Daishu Shivatama Shivam Babhuvate Dhanuhu. Shiva Sharavyaya Tavatayano Rudramridaya. Ya Te Rudra Shiva Tanura Ghora Papakashini. Tayanastanu Vashantamaya Girishantabhichakashihi. Yamisham Girishantahaste Bibharshastave. Shivangiritratam Kurumahi Gumsef Purushan Jagata. Shive Navachasatva Girishachhavadamasi. Yathanas sarvamijjagada yakshmagum sumana asata. Adhyavochadadi vakta pradhamo daivyo bhishaka. Ayiguscha sarvaan jambhayan sarvaashchayatu dhanyah. Asavyastamro aruna uta babhrusu mangalaha. Ye chemagum rudra abhito dikshushita sahasrasho vaishagum heda imahe. Asavyo vasarpati nilagrivo vilohitaha. Utainam gopa adrushanna drushannudaharyaha. Utainam vishva bhutani sadrushto mridayatinah. Namo astu nilagrivaaya sahasrakshaya midhushe. Atho ye asya satvano hantebhyo karannamaha. Pramuncha dhanvanastvamubhayorartriyorjyam. Yascha te hastaishavah parata bhagavo vapa. Avadatya dhanustvagum sahasrakshashate shudhe. Nishirya shalyana mukha shivo nasumana bhava. Vijjan dhanuh kapardino vishalyo panavagum uta. Aneshannasyeshava abhurasya nishangatihi. Yate hetirmirushtamahste babhuvate dhanuh. Tayasman vishwatastvamayaksmaya paribhuja. Namaste astvayudhaya natataya dhrushnave. Ubhabhyamutate namo bahubhyantavadhanvane. Parite dhanvano hetirasman prunaktu vishwataha. Atho ya ishudhistavare asman nidhehitam. Namo hiranyabahave senanye dishancha pataye. Namo namo vrikshebhyo harikeshebhyah pashunam pataye. Namo namah saspinjaraya tvishimate pathinam pataye. Namo namo babhlushaya vivyadhine nanam pataye. Namo namo harikeshayopavidine pushtanam pataye. Namo namo bhavasya hetyai jagatam pataye. Namo namo rudraya tatavine kshetranam pataye. Namo namah sutaya hantyaya vananam pataye. Namo namo rohitaya sthapataye vrikshanam pataye. Namo namo mantrine vanijaya kakshanam pataye. Namo namo bhuvantaye varivaskrutaya aushadhinam pataye. Namo namah uच्चैर्घोषाय krandayate pattinam pataye. Namo namah krishnavitaya dhavate satvanam pataye namaha. Namah sahamanaya nivyadhina avyadhininam pataye. Namo namah kakubhaya nishangine sthenanam pataye. Namo namo nishangina ishudhimate taskaranam pataye. Namo namo vanchate parivanchate stayunam pataye. Namo namo nicherave paricaraya ranyanam pataye. Namo namah srikavebhyo jighagum sadbhyo mushnatam pataye. Namo namo simadbhyo naktancharadbhyah pravrintanam pataye. Namo namah ushnishine giricaraya kulunchanam pataye. Namo namah ishumadbhyo dhanvavibhyascha vo namo namah atanvanebhyah pratidadhanebhyascha vo namo namah ayaschadbhyo visrujadbhyascha vo namo namosyadbhyo vidyadbhyascha vo namo namah asinebhyascha yanebhyascha vo namo namah swapadbhyo jagradbhyascha vo namo namastishtabhyo dhavatbhyascha vo namo namah sabhabhyas sabhapatibhyascha vo namo namo ashvebhyo ashvapatibhyascha vo namaha.
नम आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नम उगणाभ्यस्त्रगुं हरिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिणे चेषु धिमते च नमः तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः सृत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च केह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पगुरमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमो वह्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहिता येषां पुरुषाणाम् येषां पशूनाम् आभे मारोमो एष
तेषाम् किञ्चना ममत या ते रुद्र शिवा तनु शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृड जीवसे इमागुम् रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोदनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्चमनुरायजे पिता ददश्याम तव रुद्र प्रणीतो मानो महान्तमुतमानो अर्भकम् मानौ क्षन्तमुतमानौ क्षितम् मानो वदे पितरम् मोत मातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतन ये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान् मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रूह्यधा च नः शर्म यच्छद्विवर्हाः सुरिश्रुतम् गर्त सदयुवानम् मृगन्न भीममुपहत्नुमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायो अवस्थिरा मघवद्भ्यस्तनुष्वमेढ्वस्तोकाय तनयाय मृडय मेढुष्टम शिवतम शिवो न सुमना भव परमे वृक्ष आयुधं निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागयि विकिरिध विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवे एन्तरिक्षे भवा अधि नीलग्रीवा शितिकण्ठा शर्वा अधः क्षमाचराः नीलग्रीवा शितिकण्ठा दिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पतिरक्षय ऐलभृदाय व्यधः ये तीर्थानि प्रचरन्ति श्रिकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्या ये एन्तरिक्षे ये दिव्येषामन्नौ वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यद्विष्मो यश्च नो द्वेष्टितं वोचम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् गर्भाष्टमे वत्साष्टमे द्रविष्टमे द्रवीचमे दित्यवाचमे दित्यौहीचमे पञ्चाविष्टमे पञ्चावीचमे त्रिवत्सश्चमे त्रिवत्साचमे तुर्यवाचमे तुर्यौहीचमे पष्टवाचमे पष्टौहीचम उक्षाचमे वशाचमरुषभश्चमे वेहच्चमे नड्वाञ्चमे धेनुश्चम आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् ॐ शान्ति शान्ति शान्तिः यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनाप्यायते
विश्वस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि तमुष्टु ह्यस्विषु सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेसौ मनसाय रुद्रन्नमोभिर्देवमसुनन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो यगुं जीवाभिमर्षणः ॐ शान्ति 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 एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे षष्ठौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे पायश्च प्रसवश्च भृजश्च क्रतुश्च सुवश्च मूढा च व्यश्यश्चान्त्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च इडा देवहोर्मनुर्यज्ञने बृहस्पतिरुक्था मदानि शगुंसि षद्विश्वे देवास्तूक्तवाच पृथिवीमातर्माहि गुंसीर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्ति शान्ति शान्तिः अनेन एकादशवाररुद्रपारायणेन भगवान् सर्वात्मकः सर्वदेवता अतीतस्वरूप आदित्यात्मकरुद्रस्वरूपे सा ईश्वरः सुप्रीतो सुप्रसन्नो वरदो भूत्वा सर्वसम्प्रदाय सम्पन्नं धर्मेण पूर्णं मानवजातिं साध्व्या शक्त्या च सम्प्रदाय सम्पन्नम् एकं प्रपद्यन्ते भूतलस्य सुन्दरत्वं च आत्मानं सुशान्तं मुक्तिं च प्रार्थयता वयं प्रार्थयामः. Now we will be saying the Aparadakshama Stotram, and we will be offering all this what we chanted now collectively at the lotus feet of Bhagavan. Sai Ram. Om yadaksharapadabrashtam matrahinam tu yadbhavet तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तुते. विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व साईश्वर. अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व साईश्वर. अन्यथा शरणं नास्ति त्वमेव शरणं मम. तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वर. हरिः ओं तत्सत् श्री साईश्वरार्पणमस्तु. स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महीं महिषाः. गोब्राह्मणेभ्यः शुभमस्तु नित्यम्. समस्तलोकाः सुखिनो भवन्तु. समस्तलोकाः सुखिनो भवन्तु. समस्तलोकाः सुखिनो भवन्तु. ॐ शान्ति
काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितः सज्जनाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधनात् पदनात् सन्तु जीवन्तु शरदश्शतम् अनायासेन मरणं विना दैन्येन जीवितं देहि मे कृपया सायिन् त्वयि भक्तिमचञ्चलां देहान्ते तव सान्निध्यं देहि मे कृपया प्रभो देहान्ते त्वयि सायुज्यं देहि मे कृपया प्रभो ओम तत्सत् साईश्वरार्पणमस्तु. With the supreme grace and blessings of Bhagavan, we have concluded the Ekadasi Rudram at the divine feet of Sai Bhima Shankar for the welfare of the entire humanity. We have to congratulate each one of you for chanted so beautifully last 3 days with Eka Kantham. And it is really, really wonderful that it has been concluded such a wonderful way. Today morning, when you went to the temple, you had the apprehension that the weather may not cooperate. But see, so beautifully, Bhagavan has arranged for all of you. Swami's grace and blessings will be all off every one of you. Swami's blessings will be there at all point of time in your life. Jai Sai Ram. Now we will have the food prayer followed by the Maha Mangala Arati. If any announcement has to be, sir. साई भक्तों को और मेरे बहन और भाइयों को प्रेम पूर्वक साई राम। जैसे हमारे गुरुजी ने कहा, पिछले 3 दिन से महाराष्ट्र वेस्ट में ये एकादशी रुद्रम का हमारा जो पर्व चल रहा है, उसका समापन आज भीमा शंकर में हुआ है 3 दिन का प्रोग्राम का। इसके आगे वो कायम चलने वाला है, वो तो पता है हम लोग को। परंतु इसके पीछे की एक छोटी सी लीला अभी मेरे एक मित्र ने मुझे बताई, वो मैं आप सबको बताने चाहता हूँ कि स्वामी ने ये 3 दिन कैसे चुने हैं। 3 शुभ दिन, और इन तीनों दिनों में कुछ ना कुछ शुभ है, और वो मैं आपको पढ़ के ही सुनाऊंगा। 30 मई को जब कृष्णेश्वर में ये कार्यक्रम हुआ, उस दिन विनायक चतुर्थी थी। 31 मई को जब त्र्यंबकेश्वर में ये कार्यक्रम हुआ, उस दिन अहिल्याबाई होलकर जी का जन्मदिन था। और अहिल्याबाई होलकर महाराष्ट्र में, पूरे महाराष्ट्र में ये बहुत मशहूर हैं, क्योंकि उन्होंने सबसे ज़्यादा शंकर भगवान के मंदिरों का जीर्णोद्धार किया है। और तीसरा, आज 1 जून अरण्य षष्ठी है। अरण्य मतलब विल्डरनेस, मतलब जंगल, फॉरेस्ट, और आज हम यहाँ जंगल में ही बैठे हैं। इन बारों में हम, इस बारों में हम कभी सोचते नहीं हैं, लेकिन ऐसे मन में आया मेरे एक मित्र के, उसने मुझे सुझाया कि आप ये ज़रूर बताइए, सबको ये लीला स्वामी की पता लगे कि कैसे स्वामी ने ये 3 दिन चुने हैं। हालांकि ये प्रोग्राम कभी और चुना गया था, लेकिन इन 3 दिनों का ये महत्व है, इसीलिए स्वामी ने ये चुना और हमें ये प्रेरणा दी तीनों डिस्ट्रिक्ट्स को कि इस प्रोग्राम को हर एक चीज़ में उन्होंने गाइड किया। और आप सब ने हमारे जो भी आपकी असुविधा हुई, उसके लिए मैं तहे दिल से आपका माफ़ी मांगता हूँ। लेकिन आपने कभी किसी ने कुछ बोला नहीं, जो भी था, जिस भी परिस्थिति में आप थे, उसको आनंद से आपने निभाया, क्योंकि आपका मकसद स्वामी के चरणों में ये पर्व को अर्पण। अभी हम 12 ज्योतिर्लिंग यात्रा जो है, इसमें वी स्टार्टेड फ्रॉम सोमनाथ एंड
Nageshwar on April 26th and 27th. अप्रैल 26 और 27 तारीख को हम सोमनाथ और नागेश्वर में द्वादशी ज्योतिर्लिंग का पहला जो पर्व समर्पण किया था। दूसरा जो पर्व है अभी मई जून 30, 31 और 1 जून में 3 दिन अभी यहाँ पे कृष्णेश्वर, त्र्यंबकेश्वर और भीमाशंकर में करके स्वामी के चरणों में समर्पित किया है। अभी अगला भाग सबको क्यूरियोसिटी रहेगा, तो अगला जो रहेगा दैट विल बी इन जुलाई 18th and 19th 18 और 19 18 आणि 19 तारखेला है जुलैला। और दिस विल बी इन मध्य प्रदेश नियर इंदौर। वी हैव ओंकारेश्वर और महाकालेश्वर, ये जो 2 मंदिरों में होने वाला है। आई रिपीट, जुलाई 18th and 19th, दिस विल बी फ्राइडे एंड सैटरडे। और these 2 Jyotirlingas are in Madhya Pradesh near the city of Indore. Jai Sai Ram. अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। ओम शांति शांति शांति। हरे शशि शांति शांति शांति। समस्तलोकाः सुखिनो भवन्तु। समस्तलोकाः सुखिनो भवन्तु। समस्तलोकाः सुखिनो भवन्तु। शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की जय। जय बोलो भीमा शंकर महादेव की जय। National level function, it is next to impossibility, but with Swami's grace, these people have tirelessly worked and it has become a reality today. I pray to Bhagavan to bless all of them profusely at all point of time. Jai Sai Ram.